श्रीस्वधास्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमवाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतान्नां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यां यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां। पुरासि त्वां स्वधा गोपी गोलोके राधिका सखी धृतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोकाद् विश्वमागता कृष्णा श्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा साराधया पुरा। तस्याः शापेन साध्वस्ता गोलोकाद् विश्वमागता कृष्णालिङ्गन पुण्येन सम्भूद्वहनि कामिनी। पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। सा सुशीलाभिधा गोपी पुरासीद्राधिका सखी उवाच दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तत्शापात् गोलोकाद् विश्वमागता। कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येव मुक्ता स ब्रह्म ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य युस्ते च पितरस्य प्रहर्षिताः। स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्यामि शेषतः यज ज्ञात्वा नेह भूयोऽन्यज ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु
कश्चिद्यतति सिद्धये यततामविसिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकारम् इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहु यैदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरसं नृषु पुण्यो गन्धः पृथिव्यां च तेजसश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितां नाभिजानाति मामेभ्यः परमव्ययां दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतनो मूढा प्रपद्यन्ते नराधमा मायया प्रहृतज्ञान आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जना सुकृतनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवेति ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञाना प्रपद्यन्तेऽन्यदेवता तं तं नियममास्थाय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्य चलां श्रद्धां तामेव विददाम्यहं स तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मय्येव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तु ममाव्ययमनुत्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ति मां दृढव्रता
जरामरणमोक्षाय मामाश्रित्यतन्ति ये ते ब्रह्म तद्विदुः कृष्ण मध्यात्मं कर्म चाखिलं साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। रुचिर्वाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सदुत्तरे। नमस्येऽहं पितॄन् स्वर्गे ये तर्पयन्ते महर्षिभिः श्राद्धैर्मनुमैर्भक्त्या भुक्तिमुक्तिमभुप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धा सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैर्सकलैर्रूपहारैरनुत्तमै। नमस्येऽहं पितॄन् भक्त्या ये चर्यन्ते गुह्यकैर्दिवि तं मयत्वेन वाञ्छद्भिर्ऋद्धिमायन्त किं पराम्। नमस्येऽहं पितॄन् मर्त्यैरर्चयन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैरर्चयन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्रजापत्यप्रदायिनः। नमस्येऽहं पितॄन्येवै तर्पयन्तेरण्यवासिभिः वह्ने श्राद्धैर्यताहारैस्तपोनिर्धूर्तकल्मषै। नमस्येऽहं पितॄर्विप्रैर्नैष्टिकैर्धर्मचारिभिः यं संयात्मभिर्नित्यं सन्तर्पयन्ते समाधिभिः। नमस्येऽहं पितॄन् श्राद्धैर्राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिर्वलोकद्वयफलप्रदान्। नमस्येऽहं पितॄन् वैश्यैरर्चयन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः सन्तर्पयन्ते जगत्कृष्णं नाम्नाख्याताः सुकालिनः। नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरै सन्तर्पयन्ते सुधाहारास्त्यक्तदम्भमदै सदा। नमस्येऽहं पितॄन् श्राद्धैरर्चयन्ते ये रसातले भोगैरशेषैर्विधिर्वन्न नागैर्कामानभिप्सुभिः। नमस्येऽहं पितॄन् श्राद्धैर्सर्वे सन्तर्पितान् सदा तत्रैर्विधिवन्मन्त्र भोगसम्पत्समन्विते। पितॄन्नमस्ये निवसन्ति साक्षाद्ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम्। पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ता यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरात्मैष विमुक्तहेतून्। पितॄन्नमस्ये दिवये च मूर्ता स्वधा भुजः काम्यफलाभिसन्धौ प्रदानसक्ता सकलेप्सितानां विमुक्तिदायेन विसंहितेषु तृप्यन्ते तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि सोमस्यैरश्मिसुरेर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नयतोर्गैर्गन्धादीना पुष्टिमितो व्रजन्तु येषां हुताग्नौ हविषा च तृप्तिर्ये भुजन्ति विप्रशरीरसंस्था ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खण्डमांसेन सुरेरभीष्टे
कृष्णैतिलैर्दिव्यमनोहरैश्च कालेन साकेन महर्षिवर्ये सम्प्रीणितास्ते मुदमत्र यान्तु कव्यान्नशेषाणि च यान्यभीष्टान्यतीव तेषां मम पूजितानां तेषां च सन्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतीर्चां मासान्तपूज्या भुवयेष्टकासु ये वत्सरान्तेभ्युदये च पूज्या प्रयान्तु ते मे पितरुत्र तुष्टिं पूज्या द्विजानां कुमरेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णा तथा विशाम्ये कनकावदाता नीलिप्रभाशूद्रजनस्य ये च तेस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यवितृप्तहेतुर्स्रन्ति कव्यानि शुभाहृतानि तृप्तास ये भूतिसृजो भवन्ति तृप्यन्तु तेस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरास्तथोग्रा तीर्णाशयन्तु त्वशिवं प्रजानाम् आद्यासुराराममरेश पूज्यास्तृप्यन्तु तेस्मिन् प्रणतोऽस्मि तेभ्यः अग्निख्वाता वर्हिखद आज्यपासोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निख्वाता पितृगणा प्राचीं रक्षन्तु मे दिशं तथा वर्हिखदा पान्तु यां यां मे पितरः सदा प्रतीचीनमाज्यपास्तद्व उदीचीमभिसूमपा रक्षो भूतपिशाचतेभ्यस्तथैवासुरदूषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्या शुभाननः भूदितो भूतकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्धः षडिमेते गणा स्मृता वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गणा स्मृता महान् महात्मा महितो महिमावान् महाबल गणा पञ्च तथैवेते पितॄणां पापनाशन सुखदो धन्यदाश्चान्यो धर्मदोदन्यस्य भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणा येर्व्याप्तमखिलं जगत् तैवात्र पितृगणास्तुष्यन्तु च मदाहितात् मार्कण्डे उवाच एवं तु स्तुवतस्तस्य तेजसोराशिरुत्थितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहस्तेजः समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिर्वाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तोर्षाणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसुस्तथा तन्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्रो नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः
नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणि योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवन्यान् नमस्यामि पितॄन्नहम् अग्निसोममयं विश्वं यद एतदशेषतः ये च तेजस ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। श्री स्वधा स्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमवाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतान्नां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यां यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्वितां पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासे त्वां स्वधा गोपी गोलोके राधिका सखी धृतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका शापात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरं वसन्ती रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा साराधया पुरा तस्याः शापेन साध्वस्ता गोलोकाद् विश्वमागता कृष्णालिङ्गन पुण्येन सम्भूद्वहनि कामिनी पवित्ररूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव नरो मुच्येत पातकात् सा सुशीलाभिधा गोपी पुरासीद्राधिका सखी उवाच दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तत्शापात् गोलोकाद् विश्वमागता कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया इत्येव मुक्ता स ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः
स्वधासाविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्रापययुस्ते च पितरस्य प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्यामि शेषतः यज् ज्ञात्वा नेह भूयोऽन्यज् ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामविसिद्धानां कश्चिन्मां वेति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कारम् इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहु यैदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरसं नृषु पुण्यो गन्धः पृथिव्यां च तेजसश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं वां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायां वीतां तरन्ति ते न मां दुष्कृतनो मूढा प्रपद्यन्ते नराधमा मायया प्रहृतज्ञान आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जना सुकृतनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवेति ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञाना प्रपद्यन्तेऽन्यदेवता तं तं नियममास्थाय प्रकृत्या नियता स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्य चलां श्रद्धां तामेव विददाम्यहं स तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मय्येव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि
अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तु ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ति मां दृढव्रता जरामरणमोक्षाय मामाश्रित्यन्ति ये ते ब्रह्म तद्विदुः कृष्ण मध्यात्मं कर्म चाखिलं साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। रुचिर्वाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सदुत्तरे नमस्येऽहं पितॄन् स्वर्गे ये तर्पयन्ते महर्षिभिः श्राद्धैर्मनुमैर्भक्त्या भुक्तिमुक्तिमभुप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धा सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैर्सकलैर्रूपहारैरनुत्तमै नमस्येऽहं पितॄन् भक्त्या ये चर्यन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमायन्त किं परां नमस्येऽहं पितॄन् मर्त्यैरर्चयन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्चयन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्रजापत्यप्रदायिनः नमस्येऽहं पितॄन्येवै तर्पयन्तेरण्यवासिभिः वह्नि श्राद्धैर्यताहारैस्तपोनिधूर्तकल्मषै नमस्येऽहं पितॄर्विप्रैर्नैष्टिकैर्धर्मचारिभिः यं संयात्मभिर्नित्यं सन्तर्पयन्ते समाधिभिः नमस्येऽहं पितॄन् श्राद्धैर्राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिर्वलोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्यैरर्चयन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः सन्तर्पयन्ते जगत्कृष्णं नाम्नाख्याताः सुकालिनः नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरै सन्तर्पयन्ते सुधाहारास्त्यक्तदम्भमदै सदा नमस्येऽहं पितॄन् श्राद्धैरर्चयन्ते ये रसातले भोगैरशेषैर्विधिर्वन्न नागैर्कामानभिप्सुभिः नमस्येऽहं पितॄन् श्राद्धैर्सर्वे सन्तर्पितान् सदा तत्रैर्विधिवन्मन्त्र भोगसम्पत्समन्विते पितॄन्नमस्ये निवसन्ति साक्षाद्ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारपूजास्ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ता यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरात्मेष विमुक्तहेतून् पितॄन्नमस्ये दिवये च मूर्ता
स्वधा भुजः काम्यफलाभिसन्धौ प्रदानसक्ता सकलेप्सितानां विमुक्तिदायेन विसंहितेषु तृप्यन्ते तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि सोमस्यैरश्मि सूर्यैर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नयतोर्गैर्गन्धादीना पुष्टिमितो व्रजन्तु येषां हुताग्नौ हविषा च तृप्तिर्ये भुजन्ति विप्रशरीरसंस्था ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खण्डमांसेन सुरेरभीष्टे कृष्णैतिलैर्दिव्यमनोहरैश्च कालेन साकेन महर्षिवर्ये सम्प्रीणितास्ते मुदमत्र यान्तु कव्यान्नशेषाणि च यान्नभीष्टान्यतीव तेषां मम पूजितानां तेषां च सन्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतीर्चां मासान्तपूज्या भुवयेष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्या प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमरेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णा तथा विशाम्ये कनकावदाता नीलिप्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यवितृप्तहेतुर्स्रन्ति कव्यानि शुभाहृतानि तृप्तास ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरास्तथोग्रा तीर्णाशयन्तु त्वशिवं प्रजानाम् आद्यासुराराममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निख्वाता वर्हिखद आज्यपासोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निख्वाता पितृगणा प्राचीं रक्षन्तु मे दिशं तथा वर्हिखदा पान्तु यां यां मे पितरः सदा प्रतेचीनमाज्यपास्तद्व उदीचीमभिसूमपा रक्षो भूतपिशाचतेभ्यस्तथैवासुरदूषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्या शुभाननः भूदितो भूतकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्धः षडिमेते गणा स्मृता वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गणा स्मृता महान् महात्मा महितो महिमावान् महाबल गणा पञ्च तथैवेते पितॄणां पापनाशना सुखदो धन्यदाश्चान्यो धर्मदोदन्यस्य भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणा येर्व्याप्तमखिलं जगत् तैवात्र पितृगणास्तुष्यन्तु च मदाहितात् मार्कण्डे उवाच एवं तु स्तुवतस्तस्य तेजसोराशिरुत्थितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहस्तेजः समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिर्वाच
अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तोर्षाणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसुस्तथा तन्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्रो नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणि योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवन्यान् नमस्यामि पितॄन्नहम् अग्निसोममयं विश्वं यद एतदशेषतः ये च तेजस ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। श्रीस्वधा स्तोत्रम् ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाचपेयफलं लभेत् स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमवाप्नोति कालतर्पणयोस्तथा श्राद्धकाले स्वधा स्तोत्रं यः शृणोति समाहितः लभेत् श्राद्धशतानां च पुण्यमेव न संशयः स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यां यः पठेन्नरः प्रियां विनीतां स लभेत् साध्वीं पुत्रां गुणान्वितां पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा बहिर्मनमनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे नित्यानित्यस्वरूपासि गुणरूपासि सुब्रते आविर्भावस्थिरो भावः सृष्टौ च प्रलये तव ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षड्प्रशस्ताश्च कर्मिणां पुरासे त्वां स्वधा गोपी गोलोके राधिका सखी धृतुरसि स्वधात्मानं कृतं तेन स्वधा स्मृता ध्वस्ता त्वं राधिका शापात् गोलोकाद् विश्वमागता कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने कृष्णालिङ्गन पुण्येन भूता मे मानसी सुता अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया स्वाहा सा सुन्दरी गोपी पुरासीद्राधिका सखी रतो स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता कृष्णेन सार्धं सुचिरां वसन्ते रासमण्डले प्रमत्ता सुरते श्लिष्टा दृष्टा साराधया पुरा तस्याः शापेन साध्वस्ता गोलोकाद् विश्वमागता कृष्णालिङ्गन पुण्येन सम्भूद्वहनि कामिनी पवित्र रूपा परमा देवाद्यैर्वन्दिता नृभिः यन्नामोच्चारणेनैव
नरो मुच्येत पातकात् सा सुशीलाभिधा गोपी पुरासीद्राधिका सखी उवाच दक्षिणे क्रोडे कृष्णस्य च महात्मनः प्रध्वस्ता सा च तत्शापात् गोलोकाद् विश्वमागता कृष्णालिङ्गन पुण्येन सा बभूव च दक्षिणा सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता गोप्यो बभूवस्तिस्रो वै स्वधा स्वाहा च दक्षिणा कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया इत्येव मुक्ता स ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य युस्ते च पितरस्य प्रहर्षिताः स्वधा स्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्यामि शेषतः यज् ज्ञात्वा नेह भूयोऽन्यज् ज्ञातव्यमवशिष्यति मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामविसिद्धानां कश्चिन्मां वेति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कारम् इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहु यैदां धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरसं नृषु पुण्यो गन्धः पृथिव्यां च तेजसश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्तैवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितां नाभिजानाति मामेभ्यः परमव्ययां दैवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतनो मूढा प्रपद्यन्ते नराधमा मायया प्रहृतज्ञान आसुरं भावमाश्रिता चतुर्विधा भजन्ते मां जना सुकृतनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एक भक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवेति ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं
बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामैस्तैस्तैर्हृतज्ञाना प्रपद्यन्तेऽन्यदेवता। तं तं नियममास्थाय प्रकृत्या नियता स्वया। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्य चलां श्रद्धां तामेव विददाम्यहम्। स तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मय्येव विहितान् हितान्। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसाम्। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः। परं भावमजानन्तु ममाव्ययमनुत्तमम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः। मूढो यं नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन। भविष्याणि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषमुत्थेन द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते माम दृढव्रता। जरामरणमोक्षाय मामाश्रित्यतन्ति ये ते ब्रह्म तद्विदुः कृष्ण मध्यात्मं कर्म चाखिलं। साधिभूताधिदैवं मां साधियज्ञं च ये विदुः। प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। रुचिर्वाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां। देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सदुत्तरे। नमस्येऽहं पितॄन् स्वर्गे ये तर्पयन्ते महर्षिभिः। श्राद्धैर्मनुमैर्भक्त्या भुक्तिमुक्तिमभुप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धा सन्तर्पयन्ति यान्। श्राद्धेषु दिव्यैर्सकलैर्रूपहारैरनुत्तमै। नमस्येऽहं पितॄन् भक्त्या ये चर्यन्ते गुह्यकैर्दिवि। तं मयत्वेन वाञ्छद्भिर्ऋद्धिमायन्त किं परां। नमस्येऽहं पितॄन् मर्त्यैरर्चयन्ते भुवि ये सदा। श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैरर्चयन्ते भुवि ये सदा। वाञ्छिताभीष्टलाभाय प्रजापत्यप्रदायिनः। नमस्येऽहं पितॄन्येवै तर्पयन्तेरण्यवासिभिः। वह्ने श्राद्धैर्यताहारैस्तपो निर्धूर्तकल्मषै। नमस्येऽहं पितृर्विप्रैर्नैष्टिकैर्धर्मचारिभिः। यं संयात्मभिर्नित्यं सन्तर्पयन्ते समाधिभिः। नमस्येऽहं पितॄन् श्राद्धैर्राजन्यास्तर्पयन्ति यान्। कव्यैरशेषैर्विधिर्वलोकद्वयफलप्रदान्। नमस्येऽहं पितॄन् वैश्यैरर्चयन्ते भुवि ये सदा। स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः। सन्तर्पयन्ते जगत्कृष्णं नाम्नाख्याताः सुकालिनः। नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरै। सन्तर्पयन्ते सुधाहारास्त्यक्तदम्भमदै सदा।
नमस्येऽहं पितॄन् श्राद्धैरर्चयन्ते ये रसातले भोगैरशेषैर्विधिर्वन्न नागैर्कामानभिषुभिः नमस्येऽहं पितॄन् श्राद्धैः सर्वे सन्तर्पितान् सदा तत्रैर्विधिवन्मन्त्र भोगसम्पत्समन्विते पितॄन्नमस्ये निवसन्ति साक्षाद्ये देवलोके महीतले वा तथान्तरिक्षे च सुरारपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ता यजन्ति यानस्तमलिर्मनोभिर्योगीश्वरात्मेष विमुक्तहेतून् पितॄन्नमस्ये दिवये च मूर्ता स्वधा भुजः काम्यफलाभिसन्धौ प्रदानसक्ता सकलेप्सितानां विमुक्तिदायेन विसंहितेषु तृप्यन्ते तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि सोमस्यैरश्मि सूर्यैर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नयतोर्गैर्गन्धादीना पुष्टिमितो व्रजन्तु येषां हुताग्नौ हविषा च तृप्तिर्ये भुजन्ति विप्रशरीरसंस्था ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खण्डमांसेन सुरेरभीष्टे कृष्णै तिलैर्दिव्यमनोहरैश्च कालेन साकेन महर्षिवर्ये सम्प्रीणितास्ते मुदमत्र यान्तु कव्यान्नशेषाणि च यान्यभीष्टान्यतीव तेषां मम पूजितानां तेषां च सन्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतीर्चां मासान्तपूज्या भुवयेष्टकासु ये वत्सरान्तेभ्युदये च पूज्या प्रयान्तु ते मे पितरुत्र तुष्टिं पूज्या द्विजानां कुमरेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णा तथा विशाम्ये कनकावदाता नीलिप्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यवितृप्तहेतुर्स्रन्ति कव्यानि शुभाहृतानि तृप्तास ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरास्तथोग्रा तीर्णाशयन्तु त्वशिवं प्रजानाम् आद्यासुराराममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निख्वाता वर्हिखद आज्यपासोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निख्वाता पितृगणा प्राचीं रक्षन्तु मे दिशं तथा वर्हिखदा पान्तु यां यां मे पितरः सदा प्रतीचीनमाज्यपास्तद्व उदीचीमभिसूमपा रक्षो भूतपिशाचतेभ्यस्तथैवासुरदूषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्या शुभाननः भूदितो भूतकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्ध षडिमेते गणा स्मृता वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गणा स्मृता महान् महात्मा महितो
महिमावान् महाबलो गणा पञ्च तथैवेति पितॄणां पापनाशन सुखदो धन्यदाश्चान्यो धर्मदोदन्यस्य भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणा येर्व्याप्तमखिलं जगत् तैवात्र पितृगणास्तुष्यन्तु च मदाहितात् मार्कण्डे उवाच एवं तु स्तुवतस्तस्य तेजसोराशिरुत्थितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहस्तेजः समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिर्वाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तोर्षाणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसुस्तथा तन्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्रो नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवन्यान् नमस्यामि पितॄन्नहम् अग्निसोममयं विश्वं यद एतदशेषतः ये च तेजस ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः।